दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दक्षिणाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। भद्रं कर्णे विसृणीयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्त्रीरङ्गे तुस्तुभागं तस्तुनोभिः वशेम देवतमुदायोः, स्वस्ति न इन्द्रो रुद्रस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः, स्वस्ति नो बृहस्पतिर्दधातुः, ध्रुवन्ते राजावरुणो ध्रुवन्ते वा बृहस्पतिः, ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं, सुमुहूर्तमस्तु सुप्रतिष्ठितमस्तु, सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां चिन्ता आनुकूल्यता फलसिद्धिरस्तु।
వెనక్కి జరగండి. ఎవరు ముందుకు రావద్దు, ముందుకు వచ్చి నాగరాజ స్వామి ముందు ఇక్కడ त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्माति नित्यः कृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचारम् अवशिष्यम् अवपश्चात्तादोः अवपुरस्तादोः अवोत्तरात्तादोः अवदक्षिणात्तादोः अवतोर्ध्वात्तादोः अवाधरात्तादोः सर्वतो मां पाहि पाहि समन्तादोः त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दज्योतिः त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जयदं तत्त्वो जायते सर्वं जयदं तत्तिष्ठते सर्वं जयदं त्वयि लयमेष्यते सर्वं जयदं त्वयि प्रच्यते त्वं भूमिरापोणलोणिलो नभः त्वं चत्वारि वाक्परमितपदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारेषु नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म